नमस्ते प्रिय प्रेक्षकाः सम्प्रति वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी कोच्चि देशीयानां चलचित्र आस्वादकानां कृते एका सन्तोषवार्ता अस्ति। कोच्चिनगरे बहवः मल्टीप्लेक्स् सिनेमा विनोदशालाः सन्ति। अत्याडम्बरसौकर्येण MG रोड सेंट्रल स्क्वेयर व्यापारसमुच्चये प्रत्येकशब्दसंविधानयुक्तं 4K लैसन् प्रोजेक्शन सिनेमा प्रदर्शनशाला प्रारभ्यते स्म। तत्र च एकवारम् 19+200 प्रेक्षकाः चलचित्र आस्वादनं कर्तुं शक्यन्ते। नूतनचलचित्रप्रदर्शनशालाः कोच्चिन् नेडुम्बाश्शेरि विमानपत्तनदेशे च आगच्छन्ति। पुरातनप्रदर्शनशालाः नवीकृत्य तत्स्थले नूतन सिनेमाशालाश्च आगच्छन्ति। यस्य कस्यापि जनस्य स्वस्य राष्ट्रात् बहिः अन्ताराष्ट्रेषु सञ्चरितुं पास्पोर्ट् विसा प्रभृतीनि निर्बन्धानि सन्ति। एषः नियमश्च सर्वेषां राष्ट्रनेतॄणां नयतन्त्राणां राज्ञां च निर्बन्धः एव। तथापि त्रिषु व्यक्तिषु लोकेषु सर्वत्र सञ्चरितुं पास्पोर्ट् विसा आवश्यकताः न सन्ति। ते के इति भवन्तः जानन्तु। अन्ताराष्ट्रेषु सञ्चरितुं 90+ राष्ट्रेषु प्रवेष्टुं शक्तेषु प्रथमः ब्रिटिश् राजा चार्ल्स् तृतीयः। जपान् राष्ट्र चक्रवर्ती निरुहितो अस्य पट्टमहिषी मसाको चक्रवर्ती च भवति। अन्ताराष्ट्र नयतन्त्रविषये चरित्रपर राजकीय पारम्पर्ये च तेषाम् अत्युन्नत पदवीः एव अस्य निदानं। धन्यवादः।